श्रीसुब्रह्मण्यपञ्चरत्नं षडाननं चन्दनलिप्तगात्रं महोरसं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनादं ब्रह्मण्यदेवं शरणं प्रपद्ये चाज्वल्यमानं सुरबृन्दवन्द्यं कुमारधारातटमन्दिरस्थम् कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिं ददानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोराहव शोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशज्ञायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्धसिद्धिप्रदमीशपुत्रम् इष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यः श्लोकपञ्चकमिदं पठते प्रभक्त्याः ब्रह्मण्यदेवमिनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यतिष्ठम् अन्ते च गच्छति मुदा गुहसाम्यमेव